ॐ नमो भगवते वासुदेवाय। ॐ नमो नारायणाय। नारायणीयं दशकम् 8 श्लोकं 3। अस्मादृशाम् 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 पुनः अहः मुख पुनः अहः मुख पुनरहर्मुख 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 कृत्यतुल्याम् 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 अस्मादृशाम् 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 पुनरहर्मुख कृत्यतुल्याम् पुनरहर्मुख कृत्यतुल्याम् पुनरहर्मुख कृत्यतुल्याम् अस्मादृशाम् पुनरहर्मुख कृत्यतुल्याम् अस्मादृशाम् पुनरहर्मुख कृत्यतुल्याम् सृष्टिं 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 करोति अनुदिनं करोति अनुदिनं करोति अनुदिनं करोत्यनुदिनं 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 स स स भवत्प्रसादात् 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 सृष्टिं करोत्यनुदिनं स भवत्प्रसादात् सृष्टिं करोत्यनुदिनं स भवत्प्रसादात् सृष्टिं करोत्यनुदिनं स भवत्प्रसादात् अस्मादृशां पुनरहर्मुख कृत्यतुल्यां सृष्टिं करोत्यनुदिनं स भवत्प्रसादात् अस्मादृशां पुनरहर्मुख कृत्यतुल्यां सृष्टिं करोत्यनुदिनं स भवत्प्रसादात् अस्मादृशां पुनरहर्मुख कृत्यतुल्यां सृष्टिं करोत्यनुदिनं स भवत्प्रसादात् प्राक् ब्राह्मकल्प प्राक् ब्राह्मकल्प प्राक् ब्राह्मकल्प प्राक् ब्राह्मकल्प प्राक् ब्राह्मकल्प प्राक् ब्राह्मकल्प जनुषां च जनुषां च जनुषां च पर आयुषां तु पर आयुषां तु पर आयुषां तु परायुषां तु परायुषां तु परायुषां तु प्राक् ब्रह्मकल्पजनुषां प्राक् ब्रह्मकल्पजनुषां प्राक् ब्रह्मकल्पजनुषां च परायुषां तु च परायुषां तु च परायुषां तु प्राक् ब्रह्मकल्पजनुषां च परायुषां तु प्राक् ब्रह्मकल्पजनुषां च परायुषां तु प्राक् ब्रह्मकल्पजनुषां च परायुषां तु सुप्त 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 प्रबोधन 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 समा अस्ति समा अस्ति समा अस्ति समास्ति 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 सुप्त प्रबोधन समास्ति सुप्त प्रबोधन समास्ति सुप्त प्रबोधन समास्ति तदा अपि सृष्टिः तदा अपि सृष्टिः तदापि सृष्टिः सुप्तप्रबोधनसमास्ति तदापि सृष्टिः सुप्तप्रबोधनसमास्ति तदापि सृष्टिः सुप्तप्रबोधनसमास्ति तदापि सृष्टिः सुप्तप्रबोधनसमास्ति तदापि सृष्टिः प्राक् ब्राह्मकल्पजनुषां च परायुषां तु सुप्तप्रबोधनसमास्ति तदापि सृष्टिः प्राक् ब्राह्मकल्पजनुषां च परायुषां तु सुप्तप्रबोधनसमास्ति तदापि सृष्टिः प्राक् ब्राह्मकल्पजनुषां च परायुषां तु सुप्तप्रबोधनसमास्ति तदापि सृष्टिः अस्मादृशां पुनरहर्मुख कृत्यतुल्यां सृष्टिं करोत्यनुदिनं स भवत्प्रसादात् अस्मादृशां पुनरहर्मुख कृत्यतुल्यां सृष्टिं करोत्यनुदिनं स भवत्प्रसादात् अस्मादृशां पुनरहर्मुख कृत्यतुल्यां सृष्टिं करोत्यनुदिनं स भवत्प्रसादात् प्राक् ब्राह्मकल्पजनुषां च परायुषां तु सुप्तप्रबोधनसमास्ति तदापि सृष्टिः प्राक् ब्राह्मकल्पजनुषां च परायुषां तु सुप्तप्रबोधनसमास्ति तदापि सृष्टिः
प्राग्ब्राह्मकल्पजनुषां च परायुषां तु सुप्तप्रबोधनसमास्ति तदापि सृष्टिः। अस्मादृशां पुनरहर्मुखकृत्यतुल्यां सृष्टिं करोत्यनुदिनं स भवत्प्रसादात्। प्राग्ब्राह्मकल्पजनुषां च परायुषां तु सुप्तप्रबोधनसमास्ति तदापि सृष्टिः। अस्मादृशां पुनरहर्मुखकृत्यतुल्यां सृष्टिं करोत्यनुदिनं स भवत्प्रसादात्। प्राग्ब्राह्मकल्पजनुषां च परायुषां तु सुप्तप्रबोधनसमास्ति तदापि सृष्टिः। अस्मादृशां पुनरहर्मुखकृत्यतुल्यां सृष्टिं करोत्यनुदिनं स भवत्प्रसादात्। प्राग्ब्राह्मकल्पजनुषां च परायुषां तु सुप्तप्रबोधनसमास्ति तदापि सृष्टिः। अस्मादृशां पुनरहर्मुखकृत्यतुल्यां सृष्टिं करोत्यनुदिनं स भवत्प्रसादात्। प्राग्ब्राह्मकल्पजनुषां च परायुषां तु सुप्तप्रबोधनसमास्ति तदापि सृष्टिः। अस्मादृशां पुनरहर्मुखकृत्यतुल्यां सृष्टिं करोत्यनुदिनं स भवत्प्रसादात्। प्राग्ब्राह्मकल्पजनुषां च परायुषां तु सुप्तप्रबोधनसमास्ति तदापि सृष्टिः। अस्मादृशां पुनरहर्मुखकृत्यतुल्यां सृष्टिं करोत्यनुदिनं स भवत्प्रसादात्। प्राग्ब्राह्मकल्पजनुषां च परायुषां तु सुप्तप्रबोधनसमास्ति तदापि सृष्टिः।